श्री गुरुभ्यो नमः। परिभाषेन्दुशेखर ग्रंथे उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति परिभाषाम् इदानीं पठामः। तत्र संस्कृतभाषायां सर्वस्यापि शब्दस्य व्युत्पत्तिः अस्ति इति एकः पक्षः। सर्वस्यापि शब्दस्य व्युत्पत्तिः नास्ति, अपितु केषांचित् शब्दानाम् एव व्युत्पत्तिः, केषांचित् व्युत्पत्तिः नास्ति इति एवम् एकः पक्षः। सर्वेषां व्युत्पत्तिः इति स्वीकारे व्युत्पत्तिपक्षः इति व्यवहारः। तथा नास्ति केचन अव्युत्पन्नाः इति पक्षे तस्य अव्युत्पत्तिपक्षः इति व्यवहारः। व्युत्पत्तिः नाम यदा तिङन्तपदविषये तावत् तिङन्तपदे पूर्वः भागः धातुः, उत्तरभागः प्रत्ययः इति तावत् तथैव स्यात्, तत्र कोऽपि विशेषः नास्ति। परन्तु सुबन्तस्थले पूर्वः भागः प्रातिपदिकम्, उत्तरभागः सुप् प्रत्ययः इति जानीमः। पूर्वभागः प्रातिपदिकम् इति अस्माभिः उक्तं किल। प्रातिपदिकमपि कीदृशम् इत्युक्ते चतुर्विधं प्रातिपदिकम् अस्माभिः अङ्गीकर्तव्यम्। समासरूपं प्रातिपदिकं राजपुरुषः इत्यत्र राजपुरुष इति प्रातिपदिकं सु इति प्रत्ययः। राजपुरुष इति प्रातिपदिकं किं रूपम् इत्युक्ते समासरूपं प्रातिपदिकम्। एवं समासरूपप्रातिपदिकानि सन्ति। तस्य कथं विवरणम् इति पृष्टे राज्ञः पुरुषः इति वयं वदामः। एवञ्च राजपुरुषः इत्यादौ राजपुरुष इति प्रातिपदिकं समासरूपं प्रातिपदिकं, समासस्य प्रातिपदिकम् इति संज्ञा आगता तत्र। द्वितीयं किम् इत्युक्ते दाशरथिः इति वयम् इत्यादि शब्दान् शृणुमः। तत्र दाशरथी इति प्रातिपदिकं सु इति प्रत्ययः। दाशरथी इति प्रातिपदिकं कथमस्ति इति पृष्टे तच्च तद्धितान्तरूपं। दाशरथी इत्यस्य कथं व्युत्पत्तिः इति पृष्टे दशरथस्य अपत्यं पुमान् इति वयं वदामः। एवञ्च तद्धितान्तरूपं प्रातिपदिकम् इति एतत् द्वितीयं स्वीकुर्मः। अन्यत् पाचकः इति अस्तु। पाचकः इत्यत्र पाचक इति प्रातिपदिकं सु इति प्रत्ययः। पाचक इति प्रातिपदिकं किं रूपम् इति पृष्टे कृदन्तम् इति वदामः। तत्र पचति इति पाचकः इति व्युत्पत्तिः। पच् धातुः कृत् प्रत्ययः। पाचक इत्यत्र पच् धातुः कृत् प्रत्ययः कः इत्युक्ते नुल् प्रत्ययः, नुल् इति कृत् प्रत्ययः। एवञ्च नुल् रूप कृदन्तत्वात् पाचक इति कृदन्तम्। तत्र पाचक इत्यत्र पच् अक इति विद्यते किल। पच् इति प्रकृतिभागस्य कथं विवरणम् इत्युक्ते तत्र विवरणं नास्ति, पच् इति तावत्पर्यन्तमेव। तद्वत् दाशरथी इति विद्यते। तत्र दाशरथी इत्यत्र दशरथ इति प्रकृतिप्रत्ययविभागः। दशरथ इत्यस्य कथं विवरणम् इति पृष्टे तत्र दश दिक्षु अपि रथचालनयोग्यः इति तथा दश रथ इति एवं रीत्या विभागं प्रदर्शयितुं शक्नुमः। तत्र पुनरपि दश इति विद्यते किल। तत्र कथम् इति चेत् किमपि वक्तुं न शक्नुमः। राजपुरुषः इत्यत्र पश्यन्तु, राज्ञः पुरुषः इति विवरणं। राज्ञः इत्यत्र राजन् ङस् इति विद्यते। तत्र राजन् इति कथं तस्य प्रातिपदिकस्य कथं विवरणम् इत्युक्ते राजिर्दीप्तौ इति वयं वदामः। तर्हि व्युत्पत्तिः इति व्युत्पत्तिः नाम प्रकृतिप्रत्ययविभाजनं विद्यते किल। कियत्पर्यन्तं तद्विभाजनं प्रचलति इत्युक्ते धातुपर्यन्तम्। अन्ते मूलत्वेन एकं धातुमाश्रित्य तस्मात् धातोः अयं शब्दः निष्पन्नः।
इति कथनपर्यन्तं व्युत्पत्तिः प्रचलितुम् अर्हति। धातुम् अतिरिच्य पच् इति धातोः पुनः कथं विवरणं, राजरि इति धातोः कथं विवरणम् इति प्रष्टुं न शक्नुमः। तद्वदति नाम च धातुजम् आह निरुक्ते। निरुक्तकाराणाम् अयम् अभिप्रायः। सर्वमपि नाम इत्युक्ते सर्वमपि प्रातिपदिकं धातुजम् एकस्मात् धातोः व्युत्पन्नम् इति एवं रीत्या सर्वस्यापि प्रातिपदिकस्य विवरणं कर्तव्यम् इति एकः पक्षः। अत्र पश्यन्तु, राजपुरुषः इत्यत्रापि राजपुरुष इति प्रातिपदिकं समासरूपं प्रातिपदिकं, दाशरथी इत्यत्र दाशरथिः इत्यत्र दाशरथि इति तद्धितान्तरूपं प्रातिपदिकं, पाचकः इत्यत्र पाचक इति कृदन्तरूपं प्रातिपदिकम्, एतेषां विवरणं दत्तं। परन्तु डित्थः इति वदामः, तत्र कथं प्रातिपदिकं प्रातिपदिकप्रकृतिविभागः कथम् इत्युक्ते इति पृष्टे डित्थ इति प्रातिपदिकं सु इति प्रत्ययः। डित्थ इति प्रातिपदिकस्य पुनः कथं विवरणम् इति पृष्टे किमपि वक्तुं न शक्नुमः। डित्थ इत्युक्ते डित्थः एव। तर्हि अत्र प्रातिपदिकं किं रूपम् इत्युक्ते अव्युत्पन्नं प्रातिपदिकम् इत्युक्ते अस्य प्रातिपदिकस्य व्युत्पत्तिः नास्ति। राम इत्युक्ते अपि रमन्ते योगिनः अस्मिन् इति रामः इति, तत्र राम इत्यस्यापि रम्, राम इत्यत्र रम् इति धातुभागः प्रकृतिभागः, घन् इति प्रत्ययः इति वक्तुं शक्नुमः। तत्र डित्थ इत्यत्र न वक्तुं शक्नुमः इति केषाञ्चित् पक्षः। तर्हि किं जातं, सर्वस्यापि शब्दस्य व्युत्पत्तिः इति न, केचन शब्दाः अव्युत्पन्नाः सन्ति। अव्युत्पन्नाः अयं कस्यचित् महर्षेः पक्षः। केचन किम् इच्छन्ति इत्युक्ते डित्थ इत्यत्रापि कश्चन धातुः विद्यते, कश्चन प्रत्ययः विद्यते इति अङ्गीकर्तव्यम् इति केषाञ्चित् मतं। कः धातुः इत्युक्ते तत्र डित्थ इति डी इति श्रूयते किल, तर्हि डीङ् विहाय सा गतौ इति एकः धातुः तत्र स्वीक्रियताम्। इत्थ इत्यत्र था इति कश्चन प्रत्ययः स्वीक्रियताम्, उणादिशास्त्रे विद्यमानः। एवं रीत्या सर्वस्यापि नाम्नः सर्वस्यापि प्रातिपदिकस्य व्युत्पत्तिः वक्तव्या एव। सर्वमपि नाम सर्वमपि प्रातिपदिकं धातोः एव जातम् इति धातुपर्यन्तं विवरणं देयम् इति आग्रहः केषाञ्चित् ऋषीणां। सः पक्षः व्युत्पत्तिपक्षः। पाणिनेः कः पक्षः इष्टः इति आलोच्यमाने अव्युत्पत्तिपक्षः एव पाणिनेः इष्टः इति ज्ञायते। कथं पश्यन्तु, प्रातिपदिकम् इति संज्ञा कस्य भवति इति पृष्टे तदर्थं चतुर्भिः प्रकारैः प्रातिपदिकसंज्ञा भवति इति सः वदति। यः समासः विद्यते समासस्य प्रातिपदिकमिति संज्ञा भवति इति वदति। तदनन्तरं तावत् तद्धितान्तस्य प्रातिपदिकमिति संज्ञा भवति इति वदति। कृदन्तस्य प्रातिपदिकसंज्ञा भवति इति वदति। तदर्थं कृत् तद्धितसमासाश्च इति सूत्रं प्रणयति। यदि सर्वेपि शब्दाः व्युत्पन्नाः, सर्वेषामपि शब्दानां यदि व्युत्पत्तिः अवश्यं भवेत्, तादृशव्युत्पत्तिः आचार्यपाणिनेः इष्टा, तर्हि किं भवति, सर्वेपि शब्दाः कृदन्ताः भवेयुः। कथं कृदन्तः नाम कः? प्रकृतित्वेन धातुम् आश्रित्य उत्तरत्र यदि कश्चन प्रत्ययः तिङ् भिन्नः प्रत्ययः स्वीक्रियते तर्हि सः कृदन्तः। सर्वस्यापि शब्दस्य यदि डित्थ इति शब्दमेव स्वीकुर्मः, डित्थ इति डीन् विहाय सा गतौ इति डी इति धातुः, तदनन्तरं था इति यदि प्रत्ययः, तर्हि डित्थ इति कृदन्तः स्यात्। एवञ्च कृदन्तत्वादेव तस्य प्रातिपदिकसंज्ञा सिद्ध्यति। सर्वेपि शब्दाः व्युत्पन्नाः, सर्वेषां व्युत्पत्तिः अवश्यं भवत्येव। दशरथ इत्यत्र दशन् इति संख्यावाचकः शब्दः विद्यते किल, तस्यापि व्युत्पत्तिः केनचित् प्रकारेण उच्यते यदि,
तर्हि दशन् इति तदपि कृदन्तं भवेत्। रथशब्दः सोऽपि शब्दः कृदन्तः स्यात्, एवं सर्वोऽपि शब्दः कृदन्तः स्यात्। राजपुरुषः इत्यत्र राजन् इति कृदन्तं, पुरुष इति तदपि कृदन्तं स्यात्। तर्हि सर्वेषां कृदन्तानां प्रातिपदिक सर्वेपि शब्दाः कृदन्ताः इति कृत्वा कृदन्तत्वादेव प्रातिपदिकसंज्ञा सिद्ध्यति। कोऽपि अव्युत्पन्नः शब्दः नास्ति। तर्हि अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति किमर्थं तत् सूत्रं सः प्रथमं करोति? तेन सूत्रेण किं सिद्ध्यति इत्युक्ते येषां शब्दानां व्युत्पत्तिः नास्ति तेषां शब्दानां प्रातिपदिकसंज्ञा सिद्धये तत् सूत्रं कृतम्। अर्थवत् अधातुः अप्रत्ययः प्रातिपदिकम्। अप्रत्ययः इत्युक्ते प्रत्ययान्तः न स्यात्। यदि सर्वेपि शब्दाः व्युत्पन्नाः सर्वेपि प्रत्ययान्ताः भवेयुः, सर्वेपि प्रत्ययान्ताः तर्हि सर्वेपि कृदन्ताः इति अर्थः। तर्हि कृत्तद्धितसमासाश्च इति सूत्रेणेव प्रातिपदिकी तदेव सूत्रं पर्याप्तं स्यात् प्रातिपदिकसंज्ञा विधानाय। परन्तु आचार्यः तथा न कृतवान्। किं कृतवान् इत्युक्ते कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञां कृतवान्। सर கொஞ்சம் நிறுத்திடுங்க சார்.